స్టార్ట్. అందరికీ నమస్కారం. నా పేరు అరిప్రాల యోగానంద శాస్త్రి. నేను ఇప్పుడు తృతీయోధ్యాయమైన కర్మయోగాన్ని చెప్పబోతున్నాను. మా అమ్మగారి పేరు అరిప్రాల శ్రీవీణ, మా నాన్నగారి పేరు అరిప్రాల కళ్యాణ్ శాస్త్రి, మా భగవద్గీత టీచర్ పేరు సుధీరామన్. ఓం శ్రీకృష్ణాయ పరమాత్మనే నమః. శ్రీమద్భగవద్గీత అథ తృతీయోధ్యాయః కర్మయోగः. అర్జున ఉవాచ ధ్యాయసి చేత్ కర్మణస్తే మతా బుద్ధిర్జనార్దన తత్కిం కర్మణి ఘోరే మాం నియోజయసి కేశవ. వ్యామిశ్రేణేవ వాక్యేన బుద్ధిం మోహయసీవ మే తదేకం వద నిశ్చిత్య येन श्रेयोऽहमाप्नुयात्. श्रीभगवानुवाच लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ. ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनां न कर्मणारम्भात् नैष्कर्म्यं पुरुषोऽश्नुते न च सन्न्यसनादेव सिद्धिं समधिगच्छति न हि कश्चित् क्षणमपि जातु तिष्ठस्य कर्मकृत् कार्यते ह्यवसः कर्म सर्वः प्रकृतिजैर्गुणैः कर्मेन्द्रियाणि संयम्य ययास्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारः उच्यते यस्मिन्द्रियाणि मनसा नियम्यानपते अर्जुन कर्मेन्द्रियैः कर्मयोगम् असक्तस्य विशिष्यते नियतं कुरु कर्म त्वं कर्मज्यायः कर्मणः शरीरयात्रापि न प्रसिद्ध्येद कर्मणः यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्म बन्धनः तदर्थं कर्म कौन्तेय मुक्तसङ्गः सः यज्ञः प्रजा सृष्टा पुरोवाच प्रजापतिः अनेन प्रशविष्यध्वम् एष वोऽस्तुष्ट कामतुः देवान् भावयतानेन ते देवा भावयन्तु वः परस्परं भावयन्तः श्रेयः परमवाप्स्यद इष्टान् भोगान् हि वो देवान् दास्यन्ते यज्ञभाविताः तैर्दत्तान प्रदायेभ्यः यो भुङ्क्ते तेन एव सः यज्ञशिष्टस्य न सन्तः मुच्यन्ते सर्वकिल्बिषैः भुञ्जते ते त्वगं पापाः ये पचन्त्यात्मकारणात् अन्नात् भवन्ति भूतानि पर्जन्यादन्न सम्भवः यज्ञात् भवन्ति पर्जन्यः यज्ञः कर्म समुद्भवः कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षर समुद्भवम् तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम् एवं प्रवर्तितं चक्रं नानुवर्तयति हयः अघायुरिन्द्रिया रामः मोघं पार्थ स जीवति यज्ञे तपसि यस्मात् स्मरति देवस्य आत्मतृप्तस्य मानवः आत्मन्यैव च सन्तुष्टः तस्य कार्यं न विद्यते नैव तस्य कृते नार्धः न कृते नेह कश्चन न चास्य सर्वभूतेषु कश्चिदर्धव्यपाश्रयः तस्मात् असक्तः सततं कार्यं कर्म करोति यः असक्तो ह्याचरन् कर्म परमाप्नोति पूरुषः कर्म नैव हि संसिद्धिम् आस्तिका जनकादयः लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हसि यज्ञदाचरति श्रेष्ठः तत्तदेवेतरोदनः स यत् प्रमाणं कुरुते लोकस्तदनुवर्तते न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन नानुवाप्तमवाप्तव्यं वर्तयेव च कर्मणि यदि ह्यहं न वर्तेया जातु कर्मण्यतन्द्रितः मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वतः उत्सीदेयुरि मे लोकाः न कुर्यां कर्म चेदहम् शङ्करस्य च कर्तास्य उपहन्यामि मा प्रजाः सक्तः कर्मण्य विद्वांसः यदा कुर्वन्ति भारत कुर्यात् विद्वांसदा सक्तः चिकीर्षुर्लोकसङ्ग्रहम् न बुद्धिभेदं जनयेत् अज्ञानं कर्म संज्ञाम् जोषयेत् सर्वकर्माणि विद्यस्य युगत् विद्वान् युक्तस्तमाचरः प्रकृतेः क्रियमाणानि गुणैः कर्माणि सर्वतः अहंकार विमूढात्मा कर्ताहमिति मन्यते तत्त्ववित्तु महाबाहो गुणकर्म विभागयोः गुणेषु वर्तन्ते इति मत्वा न सज्जते प्रकृतेः क्रियसम्मूढाः प्रकृतेः गुणसम्मूढाः सज्जन्ते गुणकर्मसु तान् कृष्णविदो मन्दान् कृष्णविन्न विचालयेत् मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसः निराशेर्निर्ममो भूत्वा युध्यस्व विगतज्वरः ये मे मतमिदं नित्यं नानुवर्तयति हयः श्रद्धावन्तो सनूयं तं मुच्यन्ते तेऽपि कर्मभिः ये त्वे तदप्यसूयन्तः ननुतिष्ठन्ति मानवाः सर्वज्ञानविमूढांस्तान् विद्याः विद्धिनस्ताः न चेतसः सदृशं चेष्टते स्वस्याः प्रकृतिर्ज्ञानवानपि प्रकृतिं याति भूतानि निग्रहः किं करिष्यति इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषो व्यवस्थितौ तयोर्नवसमागच्छेद सौज्ञस्व परिपन्थितौ श्रेया स्वधर्मो विगुणः परधर्मस्तनुष्ठिताः स्वधर्मो निधनं श्रेयः परधर्मोऽभिभावयः अर्जुन उवाच अथ केन प्रयुक्तोऽयं पापं चरति पूरुषः अनच्छन्नपि वार्ष्णेय बलादिवपि योजितः श्रीभगवानुवाच
काम एष क्रोध एषः रजोगुणसमुद्भवः महासनो महापाप्मा विद्येहनिह वैरिणम् धूमेनाव्रियते वह्निः यथा दर्शेन माल्य च यथोल्पेनावृतो गर्भः तथा तेनेदमावृतम् आवृतं ज्ञानवेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पूरेण नलेन च इंद्रियाणि मनो बुद्धिः अस्याधिष्ठानमुच्यते एते विमोहयत्येष्टः ज्ञानवामृत्य देहिनम् तस्मात्ममिन्द्रियाण्यादो नियम्य भरतर्षभ पाप्मानं प्रदहिह्येनं ज्ञानविज्ञाननाशनम् इंद्रियाणि पराण्याहुः इन्द्रियेभ्यः परं मनः मनसस्तु परा बुद्धिः यो बुद्धेः परतस्तु सः एवं बुद्धेः परं बुद्ध्वा संस्तभ्यात्मानमात्मना जहि शत्रुं महाबाहो कामरूपदुरासदम् ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे कर्मयोगो नाम तृतीयोऽध्यायः। మ్యూట్ లో ఉన్నారండి, మ్యూట్ లో ఉన్నారు. అందు విసర్గలు లేని దగ్గర ఎందుకు అన్ని పెట్టుకుంటూ వచ్చావు? 14th శ్లోకంలో ఇక్కడ ఏం పెట్టావు? యజ్ఞ శిష్టాశిర 14th కాదు, అండ్ 14th లో ఇక్కడ విసర్గ పెట్టావు. 14లో కూడా ఆత్మన్యేవ అయితే ఆత్మన్యైవ అన్నావు. 19లో కూడా సమాచార అక్కడ విసర్గ పెట్టావు. సమాచార ఎక్కడుంది? అక్కడ సమాచారకు విసర్గ లేదు కదా, అక్కడ విసర్గ పెట్టావు. 26 లో అజ్ఞానం అయితే అజ్ఞానం అన్నావు. అజ్ఞానం కర్మ సంగిరం. సర్వకర్మాణి అయితే సర్వకర్మాణం అన్నావు అక్కడ. ఇంక ఇక్కడేమో లాస్ట్ లో కామరూప అన్నట్టున్నావు. కామరూపం దురాసదం. ఇక్కడ చేతసహ అని అన్నావు. అది విసర్గలు కొంచెం ఎక్కువ పెట్టావు, ఎందుకు చూసుకోవి. ఓకేనా? ఓకే, అవి ఓవర్కమ్ అయితే సరిపోతుంది. ఓకే, సరే, బాగా చెప్తాను. జయ గురుదత్త.